श्रीगुरुभ्यो नमः श्रीराजराजेश्वरी अष्टोत्तरशतनामावली ॐ भुवनेश्वर्यै नमः ॐ राजेश्वर्यै नमः ॐ राजराजेश्वर्यै नमः ॐ कामेश्वर्यै नमः ॐ बालात्रिपुरसुन्दर्यै नमः ॐ सर्वेश्वर्यै नमः ॐ कल्याण्यै नमः ॐ सर्वसंक्षोभिण्यै नमः ॐ सर्वलोकशरीरिण्यै नमः ॐ सौगन्धिकपरिमलायै नमः ॐ मन्त्रिणे नमः ॐ मन्त्ररूपिण्यै नमः ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ आदित्यै नमः ॐ सौभाग्यवत्यै नमः ॐ पद्मावत्यै नमः ॐ भगवत्यै नमः ॐ श्रीमत्यै नमः ॐ सत्यवत्यै नमः ॐ प्रियकृत्यै नमः ॐ मायायै नमः ॐ सर्वमङ्गलायै नमः ॐ सर्वलोकमोहाधीशान्यै नमः ॐ किङ्किरीभूतगीर्वाण्यै नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ पुराणागमरूपिण्यै नमः ॐ पञ्चप्रणवरूपिण्यै नमः ॐ सर्वग्रहरूपिण्यै नमः ॐ रक्तगन्धकस्तूरीविलेप्यै नमः ॐ नायिकायै नमः ॐ शरण्यायै नमः ॐ निखिलविद्येश्वर्यै नमः ॐ जनेश्वर्यै नमः ॐ भूतेश्वर्यै नमः ॐ सर्वसाक्षिण्यै नमः ॐ क्षेमकारिण्यै नमः ॐ पुण्यायै नमः ॐ सर्वरक्षिण्यै नमः ॐ सकलधर्मिण्यै नमः ॐ विश्वकर्मिण्यै नमः ॐ सुरमुनिदेवनुतायै नमः ॐ सर्वलोकाराध्यायै नमः ॐ पद्मासनासीनायै नमः ॐ योगीश्वरमनोध्यायायै नमः ॐ चतुर्भुजायै नमः ॐ सर्वार्थसाधनाधीशायै नमः ॐ पूर्वायै नमः ॐ नित्यायै नमः ॐ परमानन्दायै नमः ॐ कलायै नमः ॐ अनङ्गायै नमः ॐ वसुन्धरायै नमः ॐ सुभदायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः ॐ पीताम्बरधरायै नमः ॐ अनन्तायै नमः ॐ भक्तवत्सलायै नमः ॐ पादपद्मायै नमः ॐ जगत्कारिण्यै नमः ॐ अव्ययायै नमः ॐ लीलामानुषविग्रहायै नमः ॐ सर्वमयायै नमः ॐ मृत्युञ्जयायै नमः ॐ कोटिसूर्यसमप्रभायै नमः ॐ पवित्रायै नमः ॐ प्राणदायै नमः ॐ विमलायै नमः ॐ महाभूषायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ पद्मालयायै नमः ॐ सुधायै नमः ॐ स्वाङ्गायै नमः ॐ पद्मरागकिरीटिण्यै नमः ॐ सर्वपापनासिन्यै नमः ॐ सकलसम्पत्प्रदायिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ सर्वविघ्नक्लेशध्वंसिन्यै नमः ॐ हेममालिन्यै नमः ॐ विश्वमूर्त्यै नमः ॐ अग्निकल्पायै नमः ॐ पुण्डरीकाक्षिन्यै नमः ॐ महाशक्त्यै नमः ॐ बुद्ध्यै नमः ॐ भूतेश्वर्यै नमः ॐ अदृश्यायै नमः ॐ सुभेक्षणायै नमः ॐ सर्वधर्मिण्यै नमः ॐ प्राणायै नमः ॐ श्रेष्ठायै नमः ॐ शान्तायै नमः ॐ तत्त्वायै नमः ॐ सर्वजनन्यै नमः ॐ सर्वलोकवासिन्यै नमः ॐ कैवल्यरेखिन्यै नमः ॐ नमः ॐ पद्रववारिण्यै नमः ॐ संहृदानन्दलहर्यै नमः ॐ चतुर्दशान्तकोणस्थायै नमः ॐ सर्वात्मायै नमः ॐ सर्ववक्त्रे नमः ॐ न्यायायै नमः ॐ धनधान्यनिध्यै नमः ॐ कायकृत्यै नमः ॐ अनन्तजित्यै नमः ॐ अनन्तगुणरूपिण्यै नमः ॐ त्र्यैश्वर्ये नमः इति श्री राजराजेश्वर्यष्टोत्तर शतनामावली श्री राजराजेश्वर्यष्टकम् दिने अंबाष्टकम् అని కూడా అంటారు అంబా సంభవి చంద్రమౌళి రబల అపర్ణౌమా పార్వతీ కాళీ హైమవతీ శివా త్రిణయని కాत्याయని భైరవి సావిత్రీ నవయవ్వన सुभकरी साम्राज्यलक्ष्मीप्रदा परदेवता भगवती श्रीराजराजेश्वरी अम्बामोहिनिदेवतात्रिभुवनि आनन्दसन्दायिनी वाणीपल्लवपाणिवेणुमुरलीगान प्रियालोलिनी कल्याणी उडुराजबिम्बवदना धूम्राक्षसंहारिणि परदेवता भगवती श्रीराजराजेश्वरी अम्बानुपुररत्नकङ्कणधरी केयूरहारावळी जातीचम्पकवैजयन्तीलहरी ग्रैवेयकैराजिता वीणा वेणुविनोदमण्डितकरा वीरासने संस्थिता परदेवता भगवती श्रीराजराजेश्वरी अम्बारौद्रिणि बगला ज्वालामुखी वैष्णवी ब्रह्माणि त्रिपुरान्तकी सुरनुता देदीप्यमानोज्वला चामुण्डाश्रितरक्षपोषजननी दाक्षायणी पल्लवी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बासूलधनुः कुशाङ्कुशधरी कुसे अर्धेन्दुबिम्बाधरी वाराहि मधुकैटभप्रशमनी वाणीरमा सेविता मल्लद्यासुरमोकदैत्यमथनी माहेश्वरी अम्बिका चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा सृष्टिविनाशपालनकरी आर्याभिसंशोभिता गायत्री प्रणवाक्षरामृतरसः पूर्णानुसन्धिकृता ओङ्कारी विनुता सुतार्चितपदा उद्दण्डदैत्यापहा परदेवता भगवती श्रीराजराजेश्वरी अम्बा शाश्वत आगमादिविनुता आर्या महादेवता या ब्रह्मादिपिपीलिकान्तजननी या वै जगन्मोहिनी पञ्चप्रणवादिरेफजननी या चित्कलामालिनी चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी अम्बा पालितभक्तराजदनिशम् अम्बाष्टकम् यः पठेत् अम्बालोककटाक्षवीक्षललितम् चैश्वर्यमव्याहतम् अम्बापावनमन्त्रराजपठनादन्ते च मोक्षप्रदा चिद्रूपी परदेवता भगवती श्रीराजराजेश्वरी इति श्रीराजराजेश्वर्यष्टकम्